श्रीशैलेश दयापात्रं धी भक्त्यादिगुणार्णवम्यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। श्रीमद्गीताभाष्ये षष्ठः अध्यायः पूर्वतने पञ्चमे अध्याये कर्मसन्न्यासयोगः अवलोकितः। फलसङ्गकर्तृत्व त्यागपूर्वकः कर्मयोगः एव साक्षात् भक्तियोगद्वारा मोक्षाय कल्पते। भक्तिप्रपत्तिद्वारा मोक्षम् अवापयति इत्याकारकः अंशः अवलोकितः। तत्र ज्ञानं च विवेकरूपः भगवदाराधनरूपत्वं कर्मणः इति च अभिहितम्। अतः एकरीत्या कर्मयोगः सपरिकरः निरूपितः। अतः आदौ एव भाष्यकाराः वदन्ति उक्तः कर्मयोगः सपरिकरः। सपरिकरः कर्मयोगः उक्तः कर्मसन्न्यासयोगे। कर्मयोगः एव परिकरसहितः प्रोक्तः। सन्न्यासयोगरूपेण विद्यमानः कर्मयोगः। सन्न्यासस्य त्यागः फलसङ्गकर्तृत्वत्यागः एव तस्य परिकरः। स च कर्मयोगः भगवदाराधनरूपः भवति चेदेव तद्भवितुमर्हति इत्यादिकं निखिलं तत्र प्रतिपादितम्। अतः सपरिकरः कर्मयोगः उक्तः। इदानीं यत् ज्ञानाकारः कर्मयोगः योगशिरस्कः इति अनूद्यते। सपरिकरं कर्मयोगमेव अनुसृत्य फलसङ्गकर्तृत्वत्यागपूर्वककर्मयोगः एव आत्मानुभवसाधनरूपः इत्याकारकं तत्त्वमेव अनूदितम् अनूदितुम् उपपादयितुम्। कर्मयोगः योगानां मध्ये शिरःप्रायः योगशिरस्कः। ज्ञानयोगभक्तियोगकर्मयोगः इत्येवं रूपेण योगाः बहुविधाः वर्तन्ते चेदपि तत्र प्राधान्यं कर्मयोगस्य। कीदृशस्य कर्मयोगस्य इति चेत् ज्ञानाकारस्य कर्मयोगस्य। अतः ज्ञानाकारः कर्मयोगः योगशिरस्कः। तत् किमर्थम् उपपादयति इति चेत् कर्मयोगस्यैव
प्राशस्त्यं प्रतिपादयितुं कथमपि योगानां मध्ये कर्मयोगः एव प्रधानो भवति इति दृढयितुं कथम इति चेत् अन्य अनपेक्ष योगसाधनत्वं कर्मयोगस्य वर्तते कर्मयोगस्य कृते साधनत्वमस्ति किं साधनत्वं भगवत्साक्षात्कारसाधनत्वं मोक्षसाधनत्वं भगवदनुभव आत्मानुभवसाधनत्वं वर्तते आत्मानुभवसाधनत्वं कर्मयोगस्य कथम् इति चेत् अन्य अनपेक्षसाधनत्वं कदा ज्ञानयोगेन कर्मयोगः परिपुष्टः चेदेव ज्ञानयोगेन कर्मयोगः विविक्तस्वरूपः तादृशकर्मयोगेन एषः भक्तिप्रपत्तिद्वारा मोक्षमवाप्नोति अतः तस्य निरपेक्षसाधनत्वमस्ति बहवः कर्मयोगेन ज्ञानयोगमवाप्य तद्वारा एव तदनन्तरमेव तद्वारा एव ज्ञानयोगद्वारा एव मोक्षः इत्येवं रूपेण उपपादयन्तो भवन्ति तर्हि कर्मयोगस्य स्थानमेव नास्ति वा इति चेत् तस्यापि वर्तते निरपेक्षयोगसाधनत्वम् तद्रढयितुमेव कर्मयोगे ज्ञानाकारः कीदृशः इत्युपवर्ण्य तस्य कर्मयोगस्य योगशिरस्कत्वं योगानां मध्ये प्राधान्यम् अत्र अनूद्यते यद्यपि योगानां मध्ये प्राधान्यं कर्मयोगस्य वर्तते इत्याकारकः अंशः पूर्वतने एव अध्याये कर्मसन्न्यासयोगाध्याये एव अवगतः परन्तु तद्रढयितुम् इदानीम् अनुवादः क्रियते अतः अनूद्यते इत्युक्तम् इदानीं ज्ञानकर्मयोगसाध्य आत्मावलोकनरूपयोगाभ्यासविधिः उच्यते योगसाध्य आत्मावलोकनं योगेन आत्मावलोकनं योगेन सम्बन्धेन अपृथक्सिद्धिसम्बन्धेन तस्मिन् परमपुरुषे यदा अयं लीनो भवति आत्मतत्त्वे यदा लीनो भवति तदानीं योगेन तत्सम्बन्धेन निरन्तरतैलधारावदविच्छिन्नस्मृतिसन्ततिरूप योगेन ध्यानेन अनवरत उपासनेन इत्यर्थः आत्मावलोकनं भवति तत्र अभ्यासः अपेक्षितः पुनः पुनरारम्भसंशीलनं तादृशयोगाभ्यासविधिः अत्र प्रोच्यते कीदृशः केवलकर्मयोगेन आत्मावलोकनं न ज्ञानकर्मयोग आत्मावलोकनम् अतः वदति ज्ञानेन परिपुष्टं कर्म तत्कर्मणा तत्कर्मयोगेन अध्यात्म अवलोकनम् अध्यात्म अवलोकनरूपयोगस्य अभ्यासः कर्मयोगेनैव अध्यात्म अवलोकनं भवति केवलकर्मयोगेन न ज्ञानकर्मयोगेन ज्ञानकर्मयोग अध्यात्म अवलोकन अभ्यासः
यत् तदेव उपपादयति अध्यात्म अवलोकन रूप योगाभ्यासः तादृश योगाभ्यास विधि इदानीम् उच्यते। स च कर्म तच्च तादृश विधिरेव कर्मयोगः एव एतादृशः कर्मयोगः एव योगशिरस्को भवति। सह कर्मयोगः ज्ञानावलम्बि कर्मयोगः ज्ञानाकारः कर्मयोगः। यद्यपि कर्म परन्तु तत्कृते ज्ञानाकारः वर्तते, नाम अनुसन्धेयं कर्म आराधनरूपम् अनुसन्धेयं, भगवदाराधनरूपम् अनुसन्धेयं, भगवदुपासनरूपम् अनुसन्धेयं। यदा च भगवदुपासनरूपमेव आराधनरूपमेव कर्म भवति तत्कर्म केनापि अन्येन कर्म योगे कर्मकाण्डे प्रोक्तेन फलेन सह सम्बन्धं न अवाप्नोति, अपि तु आत्मावलोकनमेव फलरूपेण निरीक्षति। अतः आत्मावलोकनसाधनरूपेणैव क्रियमाणः कर्मयोगः एषः ज्ञानाकारः कर्मयोगः। एतादृशेन ज्ञानाकारेण पवित्रितेन कर्मयोगेन कर्मानुष्ठानेन भगवदाराधनरूपकर्मानुष्ठानेन विनियोगपृथक्त्वन्यायेन केवलशुष्ककर्मार्थं यत्फलं निगदितं स्वर्गादिकम् इन्द्रलोकावादिकम् तद्विहाय साक्षात् मोक्षः एव तत्कृते अपि फलं भवति। अतः फलसङ्गत्यागः एवं कर्तृत्वत्यागः अहं करोमि इत्याकारकभावत्यागः अपि भवति, तेन ज्ञानाकारः अयं कर्मयोगः योगशिरस्को भवति। तत्कथं? पूर्वोक्तमेव तत् अनूद्य प्रतिपादयति। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। गृहे अग्निर्नास्ति, अग्निक्रिया नास्ति, इत्यनेन अयं कर्मसन्यासी न भवति। नाम कर्मत्यागेन कर्मसन्यासः न भवति। नित्यनैमित्तिकप्रायश्चित्तकाम्यादीनाञ्च निखिलानां दायित्वोचितानाञ्च वैदिकानां लौकिकानाञ्च सर्वेषां कर्मणां परित्यागेन कर्मसन्न्यासो न भवति। अक्रियः निरग्निः सन्न्यासी न, सक्रियः साग्निः सन्न्यासी। अतः वदति न च न निरग्निः न चाक्रियः सन्न्यासी, अपि तु यः करोति सः सन्न्यासी, यः करोति सः योगी। करोति इति चेत् कथं सः सन्न्यासी भवति? कार्यं करोति परन्तु कर्मफलमनाश्रितः कार्यं करोति। कर्मफलमनाश्रितः यः कार्यं करोति स एव सन्न्यासी। अग्नित्यागकरणस्य आवश्यकता नास्ति, अपेक्षा नास्ति,
अग्नेः परित्यागस्य अपेक्षा नास्ति, क्रिया परित्यागस्य अपेक्षा नास्ति, क्रिया फलस्य अग्निकार्येण उपलभ्यमानस्य फलस्य आश्रयेण न कार्यम्। तर्हि मय्यर्पित मनोबुद्धिः सर्वं मयि अर्पणं करोतु, कायेन वाचा मनसेन्द्रियैर्वा इत्याद्युक्त प्रकारेण तस्मिन् समर्प्य कर्म कुरुष्व। तदेव कर्मयोगे ज्ञानाकारः। कर्म कर्तव्यं, परन्तु कर्म फलमाश्रित्य न कर्तव्यं। कर्म फल अनाश्रयणमेव कर्मयोगे ज्ञानाकारः। अतः ज्ञानाकारः कर्मयोगः एव योगानां मध्ये शिरःप्रायः प्रधानः इत्यर्थः। सत्यं खलु, फलमपेक्ष्य कर्म करोति चेत् सः फलार्थी। निरपेक्षफलः यः कर्म करोति तदपेक्षया तु अयं न्यूनः एव, अल्पः एव। अतः वक्ति न निरग्निर्न चाक्रियः। अग्नेः परित्यागं कृत्वा क्रियासमुदयं परित्यज्य अहं तु सन्न्यासी, मत्कृते किमपि नापेक्षितम्, अहं न करोमि किमपि इति नित्यनैमित्तिकप्रायश्चित्तादिकञ्च निखिलं यद्यत् आश्रमोचितं वर्णोचितञ्च कर्म वर्तते तत्सर्वं परित्यजति चेत् सः कर्मसन्न्यासी न भवति। आश्रमानुगुणं वर्णानुगुणम् इत्युक्तत्वात् गृहस्थेन क्रियमाणं निखिलम् अनेन कर्तव्यम् इति न अपेक्षा। ब्रह्मचारिणा यत् कर्तव्यं तत्सर्वम् अनेन कर्तव्यम् इति नापेक्षा। नाम गृहस्थानां कृते यत् जातकर्म, नामकरण, अन्नप्राशनादिकं, नैमित्तिकं कर्म, प्रायश्चित्तादिकञ्च अन्यत् कर्मादिकं वर्तते तदनेन सन्न्यासिना अनुष्ठेयम् इति न अपेक्षा, अपि तु सन्न्यासधर्मानुगुणत्वेन रूपेण तदाश्रमे भूत्वा यत् कर्तव्यं तदनेन विधेयम्। सर्वप्रथमं तु अन्य आश्रमिभिः ब्रह्मचारिणा गृहस्थेन च इदं कर्म एतादृशम् एतत् स्वरूपं विधेयम् इति प्रेरणादिकं प्रदाय तत्तत् कर्मणि सह नोदनीयः। सः सन्न्यासाश्रमे विद्यमानस्य यतेः आद्यकर्तव्यरूपेण विद्यमानः, तमपि न नोदयति चेत्, प्रेरयति चेत्, न प्रेरयति चेत् तर्हि सोऽपि कर्म परित्यागं करोति। अतः अन्यः कोऽपि किमपि कर्मैव न करोति चेत् तर्हि शरीररक्षणादिकमपि न सम्भवति। आत्मोज्जीवनम् अस्तु कामं, शरीरोज्जीवनमेव विफलं भवति। अतः तादृशः तत्तादृशः कर्मसन्न्यासः नाभिहितः। स एव ज्ञानाकारः कर्मयोगे। तदत्र भाष्यं स्वर्गफलं स्वर्गादिकम् अनाश्रितः कर्मफलं स्वर्गादिकम्
अनाश्रितः कार्यं कर्म अनुष्ठे अनुष्ठानमेव अथवा अनुष्ठेयमेव। अनाश्रितः फलस्य आश्रयणं अकृत्वैव कर्म अनुष्ठेयमेव कार्यमेव। सर्वात्मना अस्मत्सुहृद्भूतपरमपुरुष आराधनरूपतया कर्मैव मम प्रयोजनं न तावत् साध्यं किञ्चिदिति यः कर्म करोति स संन्यासी। सर्वात्मना अस्मत्सुहृद्भूतः योऽयं परमपुरुषः। अयं परमपुरुषः परमात्मा समेषां सर्वेषां सर्वात्मना सुहृद्भूतः। सर्वात्मना सुहृद्भूतः इति चेत् सर्वप्रकारेण सुहृद्भूतः, मित्रस्वरूपः। अस्माकम् आत्मसखारूपेणापि केचन मित्राणि, कानिचन मित्राणि वर्तन्ते चेदपि तानि मित्राणि सर्वात्मना सुहृद्भूताः न भवन्ति। किमपि कार्यमपेक्ष्य तदन्तर्भूतत्वेनैव ते मैत्रीभावं परिरक्षयन्ति। सर्वात्मना आत्मभूताः न, सर्वात्मना आत्मभूतः परमपुरुषः एक एव। मनुष्यान्तरः कश्चित् मित्ररूपेण वर्तते चेदपि सः सर्वात्मना मित्रभूतो न भवति। तादृशं सर्वात्मभू सर्वात्ममैत्रीभावयोग्यतापि तस्मिन् नास्ति। अत एव वदन्ति अहम् एतदंशे एव अहं भवत्कृते मित्रभूतः सन् साह्यं करोमि, इतः बहिर्गच्छति चेत् तदानीम् अहं यद्यपि मित्रं तथापि त्वत्कृते सहयोगं कर्तुं न शक्नोमि इति वदति। वयमपि एवमेव, सर्वात्मना मैत्रीभावं तु नहि परिरक्षयितुमेव शक्नुमः, अस्मासु तादृशी योग्यतापि नास्ति। स च परमपुरुषः परमात्मा समेषां सर्वेषां कृते सर्वात्मना सुहृद्भूतः। वयं तदीयं सौहार्दं वाञ्छामो वा न वा, अपेक्षामहे उत न, परन्तु सः स्वीयं सौहार्दम् अस्मासु परिपूर्णरूपेण अभीतः सर्वात्मना परिरक्षयति। तदर्थमेव सः सर्वात्मना अस्माभिः सहैव अन्तर्यामिरूपेण भवति। सर्वेष्वपि कालेषु सर्वेष्वपि समयेषु सर्वेष्वपि देशेषु अस्मत्कृते अन्तर्यामिरूपेण भूत्वा सर्वथा नियमनं कुर्वन् प्रेरणादिकं प्रयच्छति। सर्वत्र अतः सर्वात्मना सुहृद्भूतत्वं केवलं तस्य अन्तर्यामिणः परमपुरुषस्य कृते एव सम्भवति, नान्यस्य कस्यापि। अतः भक्त्यत्र सर्वात्मना आत्मसुहृद्भूतः योऽयं परमपुरुषः, तस्यैव आराधनं खलु अयं कर्मयोगः। तत् स्पष्टयति परमपुरुष आराधनरूपतया कर्मैव मम प्रयोजनं। परमपुरुष आराधनमिदम्, अतः तत् कर्तव्यम्। आराधनं तु कर्तव्यम्, आराधनमेव मम प्रयोजनम्। आराधनात् किमपि फलम् इत्येवं रूपेण निरीक्षापि नास्ति। न तत् साध्यं किञ्चित्, तस्मात् आराधनात् किमपि साध्यं नास्ति। आराधनमेव साध्यं, कैङ्कर्यमेव साध्यं, सेवा एव साध्या।
सेवा कार्या इत्येव सेवा क्रियते सेवया किमपि फलस्य अपेक्षा न क्रियते। अतः कर्मैव प्रम प्रयोजनम् न तत्साध्यं किञ्चित् यः कर्म करोति तेन किमपि साध्यं नास्ति इति यः कर्म अनुतिष्ठति फलापेक्षया न कर्म कार्यमित्येव कर्म अनुतिष्ठति सः एव सन्यासी। स एव सन्यासी यतोहि कर्म फलस्य परित्यागम करोत्। कर्म फलस्य न्यासं सम्यग् अकरोत् त्यागं सम्यग् अकरोत् अतः सः सन्यासी। न तत् साध्यं किञ्चित् इति यः कर्म करोति स सन्यासी। स एव ज्ञानयोगनिष्ठः स एव ज्ञानयोगी। अनुतिष्ठति कर्म परन्तु ज्ञानयोगेन युक्तमेव कर्मयोगम् अनुतिष्ठति ज्ञानाकारं कर्म करोति इत्यर्थः। स सन्यासी स ज्ञानयोगनिष्ठश्च योगी च स एव योगी। योगे युक्तः कस्मिन् योगे कर्मयोगे निरतः स एव कर्मयोगनिष्ठश्च नितरां तिष्ठतीति निष्ठः। कर्मयोगनिष्ठश्च आत्मावलोकनरूप योग साधनभूत उभयनिष्ठः इत्यर्थः। आत्मावलोकनेपि वर्तते योग साधनभूत कर्मणि अपि अस्ति। आत्मानमेव अवलोकयति कर्मणि अपि निरतो भवति इत्यर्थः। अतः उभयनिष्ठः अयम् नाम आत्मावलोकनपूर्वक कर्मयोगानुष्ठाता इत्यर्थः। आत्मावलोकनपूर्वक कर्मयोगनिष्ठः यो वर्तते सः अन्यं कमपि फलं नापेक्षत एव। फलं नापेक्षते परन्तु कर्मणि स्थिरो भवति। अतः एतादृशः कर्मणि स्थिरः कर्मफलम् अनपेक्षमाणः एव कर्मयोगनिष्ठः। न निरग्निः न चाक्रियः न चोदितयज्ञादिकर्मसु अप्रवृत्तः न निरग्निः। आश्रमानुगुणं वर्णानुगुणञ्च प्रेरणापुरस्सरं यद्विहितं विहितस्य कर्मणः परित्यागं करोति चेत् तेन कर्मसन्न्यासः न भवति। चोदितयज्ञादिकर्मसु नाम प्रेरित विहितयज्ञादिकर्मसु यः अप्रवृत्तः सः सन्न्यासी न भवति। केवलज्ञाननिष्ठः सः। सः कर्मयोगनिष्ठः न। अतः स्पष्टयति तस्य हि ज्ञाननिष्ठा एव कर्मयोगनिष्ठस्य तु उभयमस्ति इत्यभिप्रायः। अतः अयं योगशिरस्कः ज्ञाननिष्ठः ज्ञाने एव भवति
कर्मणा कर्मणि अप्रवृत्तो भवति प्रत्युत कर्म त्यागमेव करोति नित्य नैमित्तिक प्रायश्चित्तादिकं निखिलमपि परित्यजति तादृश कर्मानुष्ठान पूर्व योग्यता रूपेण विद्यमान शरीर संबंधी शिखा यज्ञोपवीतादिकमपि अंगं कर्म अंगभूतं परित्यजति तादृश परित्यागः नहि कर्मयोगः। अतः स्पष्टयति ज्ञानवि कर्मयोगनिष्ठश्चेत् तत्र आत्मनिष्ठापि भवति इति कृत्वा उभयम् अस्ति। केवलं ज्ञाननिष्ठः चेत् तत्र उभयोः अवसरः एव न भवति। तदेव उक्तमत्र ज्ञाननिष्ठा एव कर्मयोगनिष्ठस्य तु कर्मज्ञाननिष्ठा एव तस्य हि ज्ञाननिष्ठा एव कर्मयोगनिष्ठस्य तु उभयम् अस्ति इत्यभिप्रायः। अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससन्यासी च योगी च न निरग्निर्न चाक्रियः। उक्तलक्षणे कर्मयोगे ज्ञानमपि अस्ति इत्याह नाम यत्र कर्म फलसन्यासः क्रियते कर्तृत्वत्यागः क्रियते तादृशे कर्मयोगे ज्ञानमपि अस्ति आत्मावलोकनज्ञानमपि वर्तते इत्यर्थः। आत्मावलोकनज्ञानस्य विद्यमानत्वादेव हेतोः नित्यनैमित्तिकादिकं निखिलमपि वैदिकं लौकिकं कर्मादिकम् आराधनरूपं कर्तुं शक्नोति। कस्य तस्य आत्मनः परा परमात्मनः यदि परमात्मनः आत्मा आराधनम् आराधनरूपं कर्म अनुतिष्ठति कः अनुतिष्ठति स्वयम् एषः जीवः स्वयम् अनुतिष्ठति। तर्हि स्वाम् आत्मानं जीवं परमपुरुषापेक्षया अवरं दासं शेषं मन्यमानः एषः ज्ञानाकारेणैव कर्म अनुतिष्ठन् आराधनं करोति आत्मावलोकनपुरस्सरमेव करोति। एवञ्च कर्मणि अपि सर्वत्रापि कर्मणा साध्यभूतस्य तस्य परमपुरुषस्यैव अनुसन्धानं कर्तुं प्रभवति। अतः उक्तलक्षणे कर्मयोगे ज्ञानमपि अस्ति कथमस्ति इति आह यं संन्यासमिति प्राहुः यं संन्यासमिति प्राहुः योगं तद् योगं तं विद्धि पाण्डव न ह्यसंन्यस्तसङ्कल्पो योगी भवति कश्चन। संन्यासम् इत्येवं रूपेण यद्वदन्ति तमेव योगम् इति विद्धि इति अर्जुनमेव सम्बोध्य वक्ति। हे पाण्डव संन्यासमिति यं प्राहुः तमेव योगं विद्धि न हि असन्न्यस्तसङ्कल्पः सङ्कल्पः येन न संन्यस्तः सः कश्चन योगी न भवत्येव। न ह्यसन्न्यस्तसङ्कल्पः तत्र भाष्यं ज्ञानयोगः इति आत्मा आत्मयाथात्म्यज्ञानम् इति प्राहुः तं कर्मयोगम् एव विद्धि तदुपपादयति।
ह्यसन्यस्त संकल्पो योगी भवति कश्चन इति आत्मया अथात्म्यानुसंधानेन अनात्मनि प्रकृतौ आत्मसंकल्पः सन्न्यस्तः परित्यक्तः येन सः सन्न्यस्त संकल्पः अनेवं भूतो यः सः असन्न्यस्त संकल्पः नहि उक्तेषु कर्मयोगेषु अनवे अनेवं भूतः कश्चन योगी कर्मयोगी भवति यस्य सर्वे समारंभाः कामसंकल्पवर्जिताः इति हि उक्तम्। ज्ञानयोगः इति चेत् आत्मयाथात्म्यज्ञानं, ज्ञानयोगः इति चेत् ज्ञानं नाम यथार्थज्ञानम्, आत्मविषयकं यथार्थज्ञानं, तदेव उक्तम् आत्मयाथात्म्यज्ञानम्। आत्मयाथात्म्यज्ञानं ज्ञानयोगः, तादृश आत्मयाथात्म्यज्ञानभूतं ज्ञानयोगं कर्मयोगमेव विद्धि। आत्मयाथात्म्यज्ञानरूपं ज्ञानं यद्वर्तते तदपि तम् अपि तं कर्मयोगमेव विद्धि। कथम् तदुपपादयति न ह्यसन्यस्त संकल्पो योगी भवति कश्चन संकल्पः येन न सन्न्यस्तः। अनात्मनि प्रकृतौ आत्मसंकल्पः येन न सन्न्यस्तः। तदेव वक्ति आत्मयाथात्म्य अनुसंधानेन आत्मविषयक यथार्थ ज्ञानेन अयं जीवः अयं परः तस्य परस्य स्वरूपं एतादृशं इत्थमेव इत्येवं रूपेण यः विनिश्चित ज्ञानवान् तत्तादृशः आत्मयाथात्म्य अनुसंधानेन अनात्मनि प्रकृतौ आत्मसंकल्पः। अनात्मनि प्रकृतौ एव आत्मबुद्धिः, देहे एव आत्मबुद्धिः, इन्द्रिये एव आत्मबुद्धिः, प्राणे एव आत्मबुद्धिः, बुद्धिरेव आत्मेति अन्तःकरणं मनात्मेति एतत् सर्वमपि प्रकृतिपरिणामभूतमेव खलु, प्रकृतिरेव। अन्ततो गत्वा शरीरमेव आत्मा इति ततोपि अग्रे पश्यामः चेत् पुत्रात्मवादः, पत्न्यात्मवादः, स्वकुलात्मवादः एवम् अभिमानं ग्रामपर्यन्तं गच्छति चेत् ग्रामात्मवादः, एतत् सर्वं प्रकृतौ एव आत्मबुद्धिः। प्रकृतौ आत्मसंकल्पः सन्न्यस्तः येन सः सन्न्यस्त संकल्पः। यः सन्न्यस्त संकल्पः न सः असन्न्यस्त संकल्पः। प्रकृतौ आत्मबुद्धिः यस्मिन् नास्ति सः, नाम प्रकृतौ आत्मबुद्धिर्वर्तते, प्रकृतौ एव आत्मबुद्धिः यस्य सः असन्न्यस्त संकल्पः। यः प्रकृत्यात्मबुद्धिम् आत्मवादं परित्यक्तवान् सः असन्न्यस्त संकल्पः। असन्न्यस्त संकल्पः कदापि योगी न भवति। नहि उक्तेषु कर्मयोगेषु अनेवं भूतः कश्चन कर्मयोगी भवति। प्रकृत्यादिष्वेव आत्मबुद्धिं संस्थाप्य त
तत्तादृशमेव फलादिकमेव अभिदशन् कर्म कुर्वाणः यो वर्तते सः असन्यस्त संकल्पः सः सन्यासी न भवति सः योगी न भवति। कर्मयोगेषु अनेवं भूतः कश्चन कर्मयोगी भवति यस्य सर्वे समारंभाः कामसंकल्पवर्जिताः सर्वेपि आरंभाः क्रियाकलापाः कार्याणि कर्माणि नित्यनैमित्तिकप्रायश्चित्तवैदिकलौकिकादीनि निखिलान्यपि सर्वाण्यपि कर्माणि इत्यर्थः। कामसंकल्पवर्जितानि चेत् सः योगी भवति, कामसंकल्पवर्जितो न भवति चेत् सः न योगी न च अक्रियः। इति हि उक्तम् यं संन्यासमिति प्राहुः योगं तं विद्धि पाण्डव नक्य संन्यस्त संकल्पो योगी भवति कश्चन। अतः कर्मयोगः तत्र प्रमादो न भवति चेत् सः योगं साधयति, परमपुरुषस्य सम्बन्धं साधयति। कर्मयोगः योगं साधयति यदा तत्र कर्मयोगे प्रमादो न भवति, नाम असन्न्यस्तसङ्कल्पः भवति, नाम कामसङ्कल्पवर्जितो न भवति। अतः वक्ति कामसङ्कल्पवर्जितः भवति चेत् अप्रमादः कर्मयोगः, कामसङ्कल्पवर्जितो न भवति चेत् प्रमादः कर्मयोगः। अतः प्रमादः कर्मयोगः योगं न साधयति, अप्रमादः कर्मयोगः योगं साधयति। तदेव वक्ति अग्रे कर्मयोग एव अप्रमादेन योगं साधयति इत्याह। आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। योगम् आत्मावलोकनं प्राप्तुम् इच्छोः मुमुक्षोः कर्मयोग एव कारणमुच्यते तस्य एव योगारूढस्य प्रतिष्ठितयोगस्य एव शमः कर्मनिवृत्तिः कारणम् उच्यते। यावदात्मावलोकनरूपमोक्षप्राप्तिः तावत् कर्मकार्यम् इत्यर्थः। आरुरुक्षोः मुनेः, आरोढुम् इच्छा आरुरुक्ष, आरोढुम् इच्छोः इच्छावतः इत्यर्थः। आरुरुक्षोः यः योगमार्गेण आरोहणं कर्तुम् इच्छति तादृशस्य कृते, तादृशस्य मुनेः मननशीलस्य कृते, यद् मननशीलस्य कृते कर्म योगं प्रति कारणमुच्यते। यः योगारूढः तत्कृते शमः कारणमुच्यते। एकः आरोढुम् उत्सुकः इच्छुकः, अपरः आरूढयोगः योगम् आरूढः, तत्कृते शमः कारणं, शमो नाम अन्तरिन्द्रियनिग्रहम्, इन्द्रियनिग्रहः। यः आरोढुमिच्छति तत्कृते कर्मकारणम् इत्यर्थः, अनुष्ठानम् आराधनम् इत्यर्थः। नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि कर्म तत्कृते कारणं, योगारूढस्य कृते नियमनादिकमेव कारणं।
यतोहि योगारूढः नियमनाद्यर्थं यावदपेक्षितं तत्सर्वमपि कर्मादिकमनुष्ठायैव योगमारूढः तत्कृतत्वादेव हेतोः तदीयानि मालिन्यानि अपगतानि मालिन्य अपनयन अनन्तरं सः योगमनुतिष्ठति परन्तु तत्कृते केवलं नियमनमेव अपेक्षितं भवति नियन्त्रणं प्राप्तं प्राप्तनियन्त्रणस्य परिरक्षणं कर्तव्यं खलु अनुस्यूतरूपेण अतः शमः कारणमुच्यते योगारूढस्य कृते योगम् आत्मावलोकनं प्राप्तुम् इच्छोः मुमुक्षोः योग आरुक्षोः मुमुक्षोः कर्मयोग एव कारणमुच्यते तस्य योगारूढस्य प्रतिष्ठितयोगस्य योगे योऽयं प्रतिष्ठितः यदे योगस्य एव शमः शमनं कर्मनिवृत्तिः कारणमुच्यते कर्मनिवृत्तिः इति चेत् कर्मफलनिवृत्तिः इत्यर्थः यावदात्मावलोकनरूपमोक्षप्राप्तिः तावत् कर्मकार्यम् इत्यर्थः अतः वदति योगारूढः चेत् आत्मावलोकनमभूत् तदानीं कर्म परित्यक्तं भवति स्वतः एव अपगच्छति कर्तुं न पारयति यतोहि इतः निर्गतः अतः कर्मनिवृत्तिः योगारूढस्य कृते भवति आरुरुक्षोस्तु कर्मयोगः अनिवार्य अङ्गरूपेण भवति किमर्थमिति चेत् यावदात्मावलोकनं कर्म कर्तव्यमेव यावच्छरीरपातं शरीरपादपर्यन्तमपि नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि कर्म अनुष्ठेयमेव तावत् कर्म कर्तव्यमेव अतः कर्मणि प्रमादः न भवेत् अप्रमादः एव कर्मयोगः योगं साधयति नाम भगवत्सम्बन्धम् आत्मावलोकनं साधयति यदि कर्म परित्यागं करोति यावद् आत्मावलोकनं कर्म न करोति मध्ये एव परित्यजति तर्हि प्रमादः कर्मयोगः सः प्रमादः योगकर्मयोगः न हि कदापि योगं साधयति अतः वक्ति योगारूढस्य तस्य शमः कारणमुच्यते निवृत्तिः कारणमुच्यते कर्मनिवृत्तिः उच्यते कर्मनिवृत्तिः उच्यते चेत् कर्मनिवृत्तमेव भवति अतः आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते तर्हि योगारूढः कदा भवति योगारूढस्य तस्य शमः नाम कर्मनिवृत्तिः कारणमुच्यते नाम कर्मनिवृत्तमेव भवति तर्हि योगारूढः कः योगे प्रतिष्ठितः एषः कदा भवति इत्येवं रूपेण जिज्ञासायां सत्याम् आह यदाहिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते तदा एव योगारूढः उच्यते यदा सर्वसङ्कल्पसन्न्यासी पश्यन्तु कर्मसन्न्यासी इति नोक्तं सर्वसङ्कल्पसन्न्यासी कामनादिकं यद्वर्तते इच्छादिकं यद्वर्तते फलादिकं यद्वर्तते तस्य परित्यागः करोति परित्यागं करोति चेत् सः योगारूढः योगारूढः चेत् तदानीं कर्मनिवृत्तिः शमः योगारूढस्य तस्यैव शमः कारणमुच्यते सर्वसङ्कल्पसन्न्यासी योगारूढः तादृशयोगारूढस्य कृते एव कर्मनिवृत्तिः
यदा ही नेन्द्रियार्थेषु न कर्मस्व अनुषज्यते अस्य अनुषंगः एव न भवति संगः अनुसृत्य संगः अनुषंगः इन्द्रियार्थेषु एवमेव भवति खलु एकवारं मैसूक् इत्येवं रूपेण विद्यमानभक्ष्यविशेषे जिह्वाचापल्येन सम्बन्धो भवति चेत् अनन्तरं पुनरेकवारं तदेव माधुर्यं स्मृत्वा तदपेक्षते पुनरेकवारं तदेव माधुर्यं स्मृत्वा तदपेक्षते इति तत्र प्रवृत्तो भवति चपलचित्तम् इदम् इन्द्रियं चापल्येन तत्रैव केवलम् एकवारं न गच्छति अनुगच्छति केवलम् एकवारं सङ्गो न अपि तु अनुसृत्य सङ्गः सङ्गमनुसृत्य सङ्गः सङ्गमनुसृत्य सङ्गः इन्द्रियम् इन्द्रियस्य अर्थेषु यदा अनुषङ्गं न प्राप्नोति यदा हि इन्द्रियार्थेषु कर्मसु न अनुषज्यते यदा इन्द्रियाणाम् अर्थभूतः प्रयोजनभूतेषु अर्थेषु अनुषङ्गो न भवति आसक्तो न भवति एवं तत्कर्मसु अपि नानुषज्यते तत्रापि अनुषङ्गो न भवति तदानीमेव सर्वसङ्कल्पसन्न्यासः तदानीमेव फलेन सः सम्बन्धः निर्गतो भवति सः योगी योगम् आरूढः भवति तदेव व्याख्याति अयं यदा अयं योगी आत्मैकानुभवस्वभावतया योगी परमपुरुषस्य सम्बन्धमवाप्तवान् आत्मावलोकन आरम्भेण तत्स्वभावः जातः तद्विना न स्थातुमर्हति ध्यानस्वभावः ध्यानमेव यस्य स्वभावः अनुसन्धानमेव स्वभावः आत्मावलोकन आत्मैकानुभवस्वभावः अतः इन्द्रियार्थेषु आत्मव्यतिरिक्तेषु एतेषु शब्दस्पर्शरूपरसगन्धादिषु यत् प्राकृतविषयेषु प्राकृतविषयप्राप्त्यर्थं विद्यमानतत्सम्बन्धिकर्मसु अपि न अनुषज्यते न सङ्गमर्हति विरक्तो भवति तदा हि सर्वसङ्कल्पसन्न्यासी सः एव सङ्कल्पं परित्यजति इच्छा नास्ति सः सर्वसङ्कल्पसन्न्यासी स एव योगारूढः इत्युच्यते तस्मात् आरुरुक्षोः विषयानुभव अर्हतया तदननुषङ्ग तदननुषङ्गाभ्यासरूपः कर्मयोगः एव निष्पत्तिकारणम् अतः विषयाननुषङ्गाभ्यासरूपं कर्मयोगमेव आरुरुक्षुः कुर्यात् अतः तस्मात् योगारूढः यो वर्तते सः कर्मफल अनुषङ्गात् रहितः भवति विरक्तः भवति आरुरुक्षुः यो वर्तते सः कर्मफलसङ्गः यो वर्तते तस्य अनुषङ्गः यथा न भवेत् तथा अभ्यासः कार्यः विषयानुभव अर्हतया यत् तदननुषङ्ग अभ्यासरूपः अननुषङ्ग अभ्यासः कर्म फलसम्बन्धः यथा न भवेत् तथा अभ्यासः कार्यः तदर्थं कर्मैव अनुष्ठेयं नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि भगवदाराधनरूपमेव अनुतिष्ठति चेत् फलेषु विषयेषु शब्दस्पर्शरूपरसादिषु
अनुषंगः आसक्तिः क्रमेण अल्पो भवति, अतः सः आरोढुम् इच्छुः मुमुक्षुः भवति। अतः अननुषंगाभ्यासरूपः कर्मयोगः एव तेन अननुषंगार्थं कारणरूपेण अनुष्ठेयम्। अतः विषय अननुसंग अभ्यासरूपं विषय अननुसंग अभ्यासरूपं विषय अनासक्तिरूप अभ्यासः। विषये अनासक्तिः भवेत्, विषय अनासक्तिरूप अभ्यासः कदा भवति, केन भवति चेत् कर्मयोगेन भवति। अतः तादृशं कर्मयोगमेव आरुरुक्षुः कुर्यात् इति आरुरुक्षोः कर्म योगारूढस्य कर्म इत्येवं रूपेण उभयोर्मध्ये यत् कर्म वर्तते तदैव आदृत्य उपपादयति सर्वसंकल्पसन्यासी योगारूढः। कर्म परित्यागेन सह योगारूढः न, सर्वसंकल्पसन्यासेन सह योगारूढः। यदा हि नेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसंकल्पसन्यासी योगारूढस्तदोच्यते। तदेवः उद्धरेरात्मनात्मानं नात्मानमवसादयेत्, आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मना आत्मनः। तत्र भाष्यम्, आत्मना मनसा विषयाननुशक्तेन मनसा आत्मानम् उद्धरेत्, तद्विपरीतेन मनसा विषय अनुशक्तेन मनसा आत्मानम् न अवसादयेत्। कुतः? आत्मा एव मन एव आत्मनो जीवस्य बन्धुः, तदेव मनः एव आत्मनो जीवस्य स्वस्य रिपुः। स्पष्टयति, इन्द्रियार्थेषु अनुषङ्गः न भवेत्, कर्मसु अनुषङ्गः सङ्गः भवति चेत् तदानीं फलेप्सया एव कर्म करोति, कर्मफलसन्यासं कर्तुं न शक्तो भवति। यदि इन्द्रियार्थेषु अनुषङ्गः नास्ति, आसक्तिः नास्ति, तस्य अभ्यासं करोति स एव आरुरुक्षुः। अतः आरुरुक्षुः योगस्य अभ्यासं कुर्यात्। सर्वसङ्कल्पसन्न्यासस्य अभ्यासं कुर्यात्। तदर्थं वक्ति आत्मा मनः अन्तरिन्द्रियं यद्वर्तते तदेव स्वस्य मित्रं शत्रुः अपि। अतः मनसा एव आत्मनः उद्धारं कुर्यात्, यतोहि कदाचित् मनः एव आत्मनः अवसादमपि कारयति। अतः आत्मानं आत्मना उद्धरेत् आत्मानं मनसा आत्मना न अवसादयेत् इत्येवं रूपेण आज्ञां यच्छति श्रीकृष्णः, विधानं करोति। हे, स्वकीयं यदन्तःकरणं वर्तते तेनैव स्वस्य उद्धारं कुरुष्व।
यतोहि अन्तःकरणं तत् तस्य उद्धारे उपयोगं न करोति चेत् तत् स्वस्य अनुद्धारे अधोधो गमने एव तत् कारणं भवति। अतः आत्मनः स्वस्य अवसादं मनसा न कुर्यात्, नाशः न भवेत्। तद्विपरीतेन मनसा विषय अनुशक्तेन मनसा, विषयानुशक्तं भवति चेत् मनः तदानीं तादृशेन मनसा स्वस्य अधोधोगतिरेव भवति। विषय अननुशक्तं भवति चेत् मनः तदानीं तेनैव मनसा आत्मनः उद्धारो भवति। अतः आत्मनः उद्धारं कुरुष्व मनसा विषय अननुशक्तं कृत्वा, विषये आसक्तं यथा न भवेत् तथा कृत्वा। इन्द्रियार्थेषु कर्मसु अनुशक्तम् इदम् इन्द्रियम् अन्तरिन्द्रियं मनः न भवेत्, तथा करोति चेत् उद्धारो भवति। इन्द्रियार्थेषु तत्कर्मसु मनः अनुशक्तं भवति चेत्, आसक्तं भवति चेत् नाशो भवति, अवसादो भवति, तथा न कुर्यात्, न अवसादयेत्। यतोहि मन एव बन्धुः, मन एव शत्रुः। उद्धरेरात्मनात्मानं नात्मानमवसादयेत्, आत्मैव ह्यात्मनो बन्धुः आत्मैवरिपुरात्मनः। पुनरपि बन्धुरात्मात्मनः इति तदेव उपपादयति, तदग्रे अवलोकयामः।